ओ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमम् वहाम्यहम्। सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अस्य प्रभासतीर्थस्य अधिष्ठातारः प्रातस्मरणीयाः भगवन्तः श्री सोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः श्रीपुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन च अद्य पुनरेकवारं भाद्रपदमासे कृष्णपक्षे दशम्यां सोमवासरे एतदनुसारम् अक्टोबर् मासस्य नवमदिनाङ्के त्रयोविंशति-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं समेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतः सर्वान् अभिवाद्य पुनरेकवारं मङ्गलाचरणपूर्वकमेतस्य शुभग्रन्थस्य वयं शुभारम्भं कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। अत्र ब्रह्मतत्त्वस्य चर्चा चलति, किन्तु इदं विश्वं यदस्माभिः अवलोक्यते, यद्वयं पश्यामः विश्वं, तद्विश्वं ब्रह्मणः अतिरिक्तं तत्त्वं नास्ति, तत्तत्त्वं ब्रह्मणः एव स्वरूपमस्ति इति अस्माभिः ज्ञातम्। अतः तत्र पृथग्भावः न कर्तव्यः, भेदभावः न कर्तव्यः, द्वैतभावः न कर्तव्यः। नामरूपात्मकं जगत् अस्ति, किन्तु अन्ततो गत्वा तत्सम्पूर्णमपि जगत् ब्रह्मणि एव विलीनं भवति। इदं जगत् ब्रह्मणः एव स्वरूपमस्ति। अतः तत्र भेददृष्टिः मास्तु इति अस्माभिः ज्ञातम्। यदि सत्यं भवेद्विश्वं सुषुप्ता उपलभ्यताम् यन्नोपलभ्यते किञ्चिदतो सत्स्वप्नवन्मृषा इति अस्माभिः ज्ञातम्। भेददृष्टिः न कर्तव्या, किन्तु इदं विश्वं किमपि विशिष्टं तत्त्वमस्ति। इदं विश्वं यदि सत्यमस्ति, इदं जगत् यदि सत्यमस्ति चेत् सुषुप्त्यावस्थायामपि तस्य अस्तित्वं, तस्य अनुभूतिः आवश्यकी वर्तते। किन्तु स्वप्नावस्थायां, निद्रावस्थायाम् एतत् जगत् पुनः तत् दृग्गोचरं प्रतीतं न भवति। अतः तत्र इदं विश्वं सत्यं नास्ति, इदं सत्यं जगत् नास्ति। सत्यं तत्त्वमस्ति ब्रह्मतत्त्वं, तदस्माभिः ज्ञातम्। ततः अग्रे काचित् यात्रा अस्माभिः कर्तव्या वर्तते। अतः पृथक् नास्ति जगत्परात्मनः, पृथक् प्रतीतिस्तु मृषा गुणादिवत्।
आरोपितस्यास्ति किमर्थवत्ता अधिष्ठानमाभाति तथा भ्रमेण। एतादृशः श्लोकः अस्ति। अतः पृथक् न अस्ति जगत् परमात्मनः पृथक् प्रतीतिः तु मृषा गुणादिवत् आरोपितस्य अस्ति अर्थवत्ता किम अधिष्ठानम आभाति तथा भ्रमेण इति। पुनः इदं विश्वं सत्यं नास्ति तत्सिद्धं कुर्वन्ति भगवत्पादाः। अतः पृथक् नास्ति जगत् भिन्नं ब्रह्मतत्त्वं भिन्नम् इति भिन्नता द्वयोः नास्ति। जगतः सत्ता ब्रह्मणः भिन्ना नास्ति। संपूर्णस्य जगतः अस्तित्वं ब्रह्मणि एव आगच्छति। इदं ब्रह्मतत्त्वं तादृशमस्ति यस्मिन् एकस्मिन् ब्रह्मणि संपूर्णं विश्वं संपूर्णं जगत् समाहितं भवति, पृथक् नास्ति। अत्र एतस्य श्लोकस्य यत् प्रथमं चरणमस्ति तदेव अस्माभिः विशेषतः अवलोकनीयं वर्तते। अनेन स्पष्टता भवति। विशेषतः अवलोकनीयं नाम अनेन एकेन चरणेन तस्य स्पष्टता भवति। अतः अव्ययपदम् अस्ति। अतः एतस्मात् कारणात्। अतः शब्दस्य अर्थः भवति एतस्मात् कारणात्। किं पृथक् नास्ति जगत् परात्मनः। अत्र परात्मनः इति पंचमी एकवचनं वर्तते। पंचमी एकवचनं परात्मनः परमात्मनः। परमात्मनः पृथक् इदं जगत् नास्ति। अर्थात संपूर्णमिदं जगत् परमात्मा एव अस्ति। सर्वं खल्विदं ब्रह्म। पुनरेकवारं तस्य औपनिषद् वचनस्य स्मरणं कुर्मः। औपनिषद् वचनं नाम उपनिषदः वचनम् औपनिषद् वचनम् इति तद्धितरूपं भवति। तर्हि अतः पृथक् नास्ति जगत् परात्मनः। परमात्मनः भिन्नम् इदं जगत् नास्ति। पृथक् प्रतीतिस्तु यदि अस्माभिः अनुभूयते यद् न पृथक् अस्ति, पृथक् नास्ति इति भगवत्पादाः वदन्ति, किन्तु जीवात्मनः स्वभावः ब्रह्मणः अनुभूतिः न भवति, जगतः अनुभूतिः भवति इति कृत्वा सः कथयति, सः विचारयति न जगत् भिन्नं जगदीशः भिन्नः। तर्हि पृथक् प्रतीतिस्तु मृषा गुणादिवत्। या पृथक् प्रतीतिः भवति सा मृषा अस्ति। मृषा इति अव्ययपदं वर्तते। मृषा इत्यस्य एकः अर्थः भवति मिथ्या। मृषा अर्थात् मिथ्या, मिथ्या प्रतीतिः। मिथ्या प्रतीतिः वास्तविकी इयं प्रतीतिः नास्ति। भवतु अस्माभिः जगतः अनुभवः भिन्नतया क्रियते, ब्रह्मणः अनुभवः भगवतः साक्षात्कारः जातः वा न जातः इति न जाने, सर्वे जनाः न कुर्वन्ति न अनुभवन्ति, किन्तु जगतः अनुभवः वर्तते। कारणं प्रत्यक्षमस्ति जगत्, ब्रह्मणः प्रत्यक्षं तत्त्वं नास्ति इति कृत्वा तस्य अनुभवः न भवति इति कृत्वा अस्माकं विचारः कदाचित् तस्यां दिशि भवति यत् जगतः प्रतीतिः भवति, ब्रह्मणः प्रतीतिः न भवति। तर्हि जगतः या प्रतीतिः भवति सा प्रतीतिः मृषा अस्ति, मिथ्या अस्ति। कया रीत्या? गुणादिवत्। यथा गुणानाम् आरोपणं भवति, गुणानाम् आरोपणं भवति। बाल्यकालात् सर्वेपि गुणाः न भवन्ति। यथा यथा अस्माकं वृद्धिः भवति तथा तथा गुणाः अस्मासु निहिताः भवन्ति। पश्चात् कालक्रमेण पुनः ते गच्छन्ति। गुणाः तद्वत् सत्वरजतम एतेपि त्रयः गुणाः सन्ति। एवं च शौर्यादयः गुणाः। साहित्यशास्त्रे यदि अस्माभिः चर्चा क्रियते चेत् गुणालङ्काररीतयः, वाक्यं रसात्मकं काव्यं दोषास्तस्यापकर्षकाः उत्कर्षहेतवः प्रोक्ता गुणालङ्काररीतयः, एतादृशः श्लोकः अस्ति।
साहित्यदर्पणे तत्र उक्तं वर्तते। तर्हि ये गुणाः सन्ति तेषां गुणानां कालक्रमेण आरोपणं भवति। बाल्यकालात् ते सर्वेपि गुणाः न भवन्ति। यथा यथा छात्रः विद्यालयं गच्छति, महापुरुषं सेवते, तद्वत् तस्य जीवने क्रमेण गुणानाम् आरोपणं भवति। तद्वत् एतस्मिन् विश्वस्मिन् जगति क्रमेण यथा गुणानाम् आरोपणं भवति तद्वदस्माभिरपि तत्रापि आरोपणं क्रियते। यद् इयं प्रकृतिः, इदं जगत्, इदं ब्रह्म। तर्हि क्रमेण तत्र अस्माभिः एतत् सर्वं पृथक् भावेन अवलोक्यते। तथा नास्ति। आरोपितस्यास्ति किमर्थवत्ताधिष्ठानमाभाति तथा भ्रमेण। अयं भ्रमः अस्ति। अत्र द्वौ शब्दौ प्रयुक्तौ वर्तेते। एकः शब्दः अस्ति आरोपितस्य, एवं च द्वितीयः शब्दः अस्ति अधिष्ठानम्। अधिष्ठानं तथा कर्ता, करणं च पृथग्विधम्। श्रीमद्भगवद्गीतायां यथा उक्तं वर्तते 18 अध्याये, तद्वत् अत्र अधिष्ठान शब्दस्य एकः अर्थः भवति स्थानम्। स्थानम्, अधिष्ठानं नाम स्थानं, स्थानविशेषम्। तर्हि तत्र अधिष्ठानम् आभाति, प्रतीतं भवति, अर्थवत्ता अयमपि एकः शब्दः अत्र प्रयुक्तः। किन्तु आरोपितस्य, यथा अस्माभिः कुत्रचित् आरोपः क्रियते, आरोपः क्रियते तस्य अर्थः तादृशः नास्ति यत् तथैव अस्ति। पुनः स च आरोपः अस्माभिः सिद्धः कर्तव्यः भवति। तर्हि ब्रह्मतत्त्वमस्ति, तस्मात् ब्रह्मतत्त्वात् जगत् भिन्नमस्ति इति अस्माकम् आरोपः, पुनश्च अयम् आरोपः सिद्धः कर्तव्यः भवति। यदेवं प्रकारेण इदं सिद्धं भवति। यथा व्याकरणे, व्याकरणशास्त्रं प्रविशामः, अधिकः तत्र कालः न नेयः, किन्तु शुद्ध्युपास्यं, शुद्ध्युपास्य इति एकं रूपम् अस्ति। शुद्धि धन उपास्य, पश्चात् सुधधय उपास्य, सुधधय उपास्य, अन्ततो गत्वा शुद्ध्युपास्य इति रूपं सिद्धं भवति। विविधानां सूत्राणां संयोगेन इदं रूपं सिद्धं भवति। तद्वत् अत्रापि सिद्धं कर्तव्यं भवति। केवलम् आरोपः क्रियते चेत् इदं रूपं सिद्धं न भवति, पश्चात् तत् सिद्धं कर्तव्यं भवति। अस्माकम् आरोपः अस्ति। कः आरोपः? ब्रह्मतत्त्वं भिन्नं, जगत् भिन्नं। जगतः प्रतीतिः भवति, ब्रह्मणः प्रतीतिः न भवति इति आरोपः। किन्तु एतत् सर्वमस्ति गुणादिवत्। अत्र उक्तमस्ति पृथक् प्रतीतिस्तु मृषा गुणादिवत्। गुणाः निरर्थकाः सन्ति इति न। तत्र भवभूतिः वदति उत्तररामचरिते, गुणः पूजास्थानं गुणिषु न च लिङ्गं न च वयः। यदि मनुष्यस्य जीवने पूजां कर्तुं यदि किमपि स्थानम् अधिष्ठानम् अस्ति चेत् गुणिषु, गुणः पूजास्थानं गुणिषु न च लिङ्गं न च वयः। लिङ्गं नाम पुल्लिङ्गं, स्त्रीलिङ्गं, नपुंसकलिङ्गम्, एतद् महत्त्वपूर्णं नास्ति, वयः अपि महत्त्वपूर्णं नास्ति, अपितु गुणाः एव पूजायाः स्थानं वर्तते। यदि बालकः अस्ति किन्तु गुणवान् अस्ति चेत् पूजार्हः अस्ति। तद्वत् गुणादिवत् अत्र उक्तम्। तर्हि अधिष्ठानम् आभाति तथा भ्रमेण, यथा भ्रमपूर्वकम्। अत्र भ्रमशब्दस्य एकः अर्थः भवति मोहः। भ्रमशब्दस्य एकः अर्थः भवति मोहः। अतः जगतः स्वतन्त्रम् अस्तित्वं नास्ति परमात्मनः। भगवन्तं विहाय, परमात्मानं विहाय जगतः अन्यत् किमपि अस्तित्वं नास्ति। ईश्वरः अस्ति चेत् जगतः अस्तित्वम् अस्ति, ईश्वरः नास्ति चेदपि जगतः अस्तित्वम् अस्ति इति भ्रमः। मृषा, माया, आरोपणम्, आरोपः, एते सर्वेपि शब्दाः यदि तत्र आगमिष्यन्ति, यदि इत्थम् अस्माभिः अर्थघटनं क्रियते चेत्, कया रीत्या? ब्रह्मणः भिन्नं जगत् अस्ति, आरोपः। जगतः प्रतीतिः भवति। मृषा मिथ्या प्रतीतिः अस्ति, प्रतीतिः अस्ति, किन्तु मिथ्या प्रतीतिः अस्ति। अस्माभिः विचार्यते अहं सूर्यं पश्यामि,
अहम चंद्रमसं पश्यामि, अहम समुद्रं पश्यामि, अहम वृक्षं पश्यामि, अहम नीडान् पश्यामि, अहम वृक्षान् पश्यामि, अहम खगान् पश्यामि। यद्यत् किमपि आगच्छति मम नेत्रयोः पुरस्तात् तस्य तस्य नाम्ना अस्माभिः उल्लेखपूर्वकम् उच्यते। एतत् सर्वम् एतेषां सर्वेषां समाहारः नाम जगत्। कश्चित् पृच्छति जगत् इत्यस्य अर्थः कः भवति? भवन्तः जानन्ति जगत् शब्दस्य कः अर्थः? जगत् इत्यस्मिन् शब्दे गमगच्छ धातुः अस्ति। गच्छति इति जगत्। अहर्निशं प्रतिक्षणं वर्धमानम् अग्रेव सरति यथा सरति सरति इति संसारः तद्वत् गच्छति गच्छति इति जगत्। अत्रैव स्पष्टता भवति। गच्छति इति जगत्। तर्हि जगत् गच्छति, ब्रह्मतत्त्वं तथैव तिष्ठति। ब्रह्मतत्त्वं न गच्छति, तिष्ठति। तस्य अस्तित्वं नैरन्तर्येण वर्तते, त्रिषु कालेषु अस्ति। जगत् त्रिषु कालेषु नास्ति। अत्रैव स्पष्टता भवति। भवतु विविधाः शब्दाः सन्ति, किन्तु तेषु तेषु शब्देषु कश्चिदेकः धातुः भवति। तेन धातुना यः अर्थः निष्पन्नः भवति तेन ज्ञानं स्पष्टं भवति यद् एतस्य शब्दस्य कः अर्थः, अत्र कः धातुः, अनेन किं तात्पर्यम् इति स्पष्टतया ज्ञातुं शक्यते। अतः पुनः विभोः अनुकम्पया अयं विचारः समुत्पन्नः यत् जगत् इत्यस्मिन् शब्दे कः धातुः, कश्च तस्य अर्थः, किं च तस्य कार्यं, तदत्र अस्माभिः स्पष्टं कर्तव्यं भवति। तर्हि जगत् इत्यत्र गच्छति इति जगत्। प्रतिक्षणं गच्छति, अत्र न तिष्ठति। जगतः एकः व्यवहारः चिरन्तनः, चिरं न तिष्ठति। अहर्निशं चलति, सूर्यः आगच्छति गच्छति, चन्द्रमाः आगच्छति गच्छति, एवं प्रकारेण कालचक्रं चलति। सूर्यचन्द्रमसौ किं कुरुतः? किं कुरुतः? सूर्यः किं करोति, चन्द्रः किं करोति? तर्हि एतस्य इदं यदेकं कालचक्रमस्ति तत् कालचक्रं चालयतः सूर्यचन्द्रौ कालचक्रं चालयतः। अस्माभिः विचार्यते यत् दिवसः गतः रात्रि आगता, रात्रि गता दिवसः आगतः। तर्हि एवमेव आवागमनेन एतयोः द्वयोः आवागमनेन अस्माकं जीवनचक्रं चलति इति अस्माभिः विचार्यते यद् अस्माकं जीवनचक्रं चलति, किन्तु जीवनचक्रं चलति न, जीवनं गच्छति इति कृत्वा जगत् इति कृत्वा जगतः प्रतीतिः भवति इति कृत्वा जगत् एव ब्रह्मणः भिन्नमस्ति इति अस्माभिः उच्यते। किन्तु सः तत्र आरोपः अस्ति, गुणादिवत् आरोपः अस्ति, मिथ्या अस्ति, मृषा अस्ति, निरर्थकः अस्ति, मोहः अस्ति। अतः अत्र उक्तं यत् एतस्य जगतः स्वतन्त्रम् अस्तित्वं परमात्मनः भिन्नं नास्ति इति अस्माभिः स्वीकर्तव्यं। गच्छति इति जगत्। अस्माभिः पृथक् रूपेण जगतः या कल्पना क्रियते सा कल्पना गुणादिवत् मिथ्या अस्ति। गुणाः निरर्थकाः सन्ति इति न। गुणाः पूजास्थानम् इति अस्माभिः ज्ञातं सत्यं, किन्तु जन्मनः एव गुणाः न भवन्ति। कालक्रमेण गुणानाम् आरोपणं भवति, आगच्छति। दृष्ट्वा, पठित्वा, श्रुत्वा, ज्ञात्वा, अनुभवेन, व्यवहारेण गुणानाम् आरोपणं भवति। अतः मृषा गुणादिवत् इति उक्तम्। जन्मनः एव संलग्नाः गुणाः न भवन्ति। यथा कर्णस्य जन्म जातं तस्मिन् समयेव कवचकुण्डलाभ्यां सह कर्णः अवतरितः, तद्वद् अस्माकं जन्मना एव सर्वेपि गुणाः अस्मासु निहिताः न भवन्ति। आगच्छन्ति ते गच्छन्ति। अतः गुणाः आगच्छन्ति इत्यस्य एकः अर्थः भवति गुणाः गच्छन्ति। यद् गच्छति तद् निरर्थकमस्ति, शाश्वत नास्ति, मृषा अस्ति, मिथ्या अस्ति, भ्रमः अस्ति, भ्रान्तिः अस्ति। किम् एतस्य तात्पर्यं? यत्किमपि आगच्छति, यत्किमपि आगच्छति, एतस्य अर्थः भवति यद् आगच्छति तद् गमिष्यति। गुणाः आगच्छन्ति इत्यस्य अर्थः भवति गुणाः गमिष्यन्ति। नियमः अस्ति। आगच्छति इति तदानीमेव वक्तव्यं भवति यदा गच्छति वा यदा गच्छति। कस्मिंश्चित् जन्मनि गुणाः आसन्, ते गताः,
पुनः एतस्मिन् जन्मनि ते गुणाः आगताः। तर्हि गुणादिवत् गुणानाम् आवागमनं भवति, आगच्छन्ति गच्छन्ति आगच्छन्ति गच्छन्ति इति कृत्वा गुणादिवत् इति उक्तं वर्तते। पृथक् तर्हि गुणाः यथा मिथ्या सन्ति तद्वत् अध्यारोपः अधिष्ठानात् किं पृथक् भवितुमर्हति, किन्तु तत्र भ्रमः अस्ति, आरोपणम् अस्ति, आरोपितस्य आरोपणं क्रियते। रावणः एतादृशः अस्ति इति एकः आरोपः, रामः मर्यादा पुरुषोत्तमः अस्ति इति एकः आरोपः। एवं प्रकारेण रामादिवद् वर्तितव्यं न रावणादिवत्। कियत् कालपर्यन्तम्? एकः प्रश्नः, सामान्यः प्रश्नः। भगवतः नारायणस्य द्वारं प्राप्तुं विविधानि सप्तद्वाराणि आसन्। तत्र सप्तमे द्वारे जय विजयौ स्थितौ स्तः सनत्कुमाराः गच्छन्ति। भगवान् नारायणः तत्र अस्ति। सनत्कुमाराणां भक्तिः तादृशी अस्ति, सनत्कुमाराणां समर्पणं तादृशमस्ति, सनत्कुमाराणां भावः तादृशः अस्ति, सनत्कुमारैः नियमः तादृशः अस्ति यत् सनत्कुमारेभ्यः अयम् एकः नियमः तादृशः आसीत् यत्र यदा कदापि भगवन्तं नारायणं मिलितुम् एते समर्थाः। तादृशम् एकम् एतेषां जीवनं समर्पणम् आसीत्, किन्तु जय विजयौ न जानीतः इति कृत्वा सप्तमे द्वारे षड्द्वाराणि यापितानि। सप्तमे द्वारे जय विजयौ वारयतः न गन्तव्यम्, अधः न गन्तव्यम्, अन्तः न गन्तव्यम्। सनत्कुमारः विचारयन्ति एतावत् कालपर्यन्तम् अस्माभिः भगवतः नारायणस्य सान्निध्यं लब्धम्, इदानीं भवन्तौ कौ समर्थौ तादृशौ स्तः येन भवन्तौ वारयतः। अस्माकं तु अबाधित अधिकारः वर्तते, अहर्निशं गन्तुम् अस्माकं सामर्थ्यम् अस्ति। भगवान् यस्यां कस्यामपि स्थितौ भवति तत्र गमने न कोऽपि अवरोधः, न कापि आपत्तिः, न विप्रतिपत्तिः। किमर्थं भवन्तौ वारयतः? अतः शापं यच्छन्ति। सनत्कुमारः शापं यच्छन्ति। तौ जय विजयौ वैकुण्ठात् पततः। तर्हि प्रथम जन्मनि हिरण्याक्ष हिरण्यकशिपु रूपेण पतनं, द्वितीय जन्मनि रावण कुंभकर्ण रूपेण पतनं, तृतीय जन्मनि शिशुपाल दन्तवक्त्र रूपेण पतनं। तर्हि हिरण्याक्ष हिरण्यकशिपु रूपेण यदा तयोः जय विजययोः यदा आगमनं जातं, तस्मिन् समये हिरण्याक्षे कशिपौ ये गुणाः आसन् ते एव गुणाः पुनः द्वितीय जन्मनि रावणे कुंभकर्णे च न भवन्ति। रावणे कुंभकर्णे च ये गुणाः आसन् ते एव गुणाः नाम दोषाः तु तत्र बहुभिः वर्णिताः, किन्तु तत्र गुणाः अपि आसन्। एकवारं श्रीमद्भागवत महापुराणे हिरण्यकशिपोः तपश्चर्या विषये अस्माभिः अध्ययनं क्रियते। यदि वयं पठामः तस्मिन् विषये यदि शृण्मः चेत् ज्ञानं भवति यत् कया रीत्या तपश्चर्या विहिता अनेन हिरण्यकशिपुना, कया रीत्या तपश्चर्या। तर्हि अत्र अस्माभिः इदं ज्ञेयं वर्तते यत् तत्र गुणाः अपि आसन्, किन्तु गुणानां संक्रान्तिः समानरूपेण सर्वदा न भवति। हिरण्यकशिपौ ये गुणाः आसन् ते एव गुणाः पुनः रावणे नासन्, रावणे ये गुणाः आसन् ते एव गुणाः पुनः शिशुपाले नासन्। अतः गुणानां चक्रं चलति यथा जीवनचक्रं चलति। तर्हि आरोपः क्रियते, तस्मिन् जन्मनि गुणानाम् आरोपः भवति। गतजन्मनि अस्मासु ये गुणाः आसन् ते एव गुणाः अस्मिन् जन्मनि न स्युः। अस्मिन् जन्मनि ये गुणाः सन्ति ते गुणाः अग्रिमजन्मनि यदि जन्म अस्ति चेत् ते गुणाः भविष्यन्ति वा न भविष्यन्ति इति निर्णयं दातुं न शक्यते। तद्वत् गुणानाम् आरोपः भवति। गुणानाम् आरोपः भवति। आरोपः भवति नाम कालक्रमेण भवति। बालकाः विद्यालयं गच्छन्ति बाल्यावस्थायां, प्राथमिकशालायां
तर्हि तत्र गत्वा सर्वं विलोक्य दृष्ट्वा पुनः गृहम् आगत्य तेन रूपेण सर्वं ते कुर्वन्ति। यदि इत्थम् अस्माकं विद्यालये जातम्, अस्माकं ये प्राध्यापकाः सन्ति प्राध्यापिकाः सन्ति ते एवं प्रकारेण व्यवहरन्ति, इत्थं वदन्ति, इत्थं चलन्ति, इत्थम् उपविशन्ति इति सर्वं गृहम् आगत्य ते वर्णयन्ति। कालक्रमेण ताभिः क्रियाभिः विविधानां गुणानाम् आरोपः भवति। पुनः ते चिरं न तिष्ठन्ति। बाल्यावस्थायाम् अस्मासु ये गुणाः आसन् ते गुणाः कदाचित् इदानीं न सन्ति, इदानीं ये गुणाः सन्ति ते गुणाः पुनः कदाचित् वृद्धावस्थायां न भविष्यन्ति। अतः गुणानाम् आरोपः भवति। अतः गुणादिवत् मृषा पृथक् प्रतीतिः। जगतः या प्रतीतिः भवति सा प्रतीतिः मृषा वर्तते, मिथ्या वर्तते, निरर्थका अस्ति, चिरन्तना नास्ति, शाश्वतरूपेण नास्ति, आगच्छन्ति गच्छन्ति। जगतः अपि अयं स्वभावः वर्तते। जगत् अपि पूर्वं नासीत्। यावत् आयुः परमात्मनः अस्ति तावत् एव आयुः पुनः एतस्य जगतः नास्ति, किन्तु तावत् एव आयुः एतस्य आत्मनः अस्ति इति अस्माभिः पूर्वं ज्ञातं वर्तते। पूर्वं जगत् नासीत्, इदानीम् अस्ति, भविष्यत्काले पुनः इदं जगत् न भविष्यति। अतः अत्र ब्रह्म सत्यम् अस्ति, जगत् मिथ्या अस्ति। सर्वं खल्विदं ब्रह्म इति ब्रह्म एव सर्वम् अस्ति, कारणं सर्वेषु कालेषु इदं ब्रह्म तत्त्वम् एकम् एव अस्ति। यदि जगत् सर्वेषु कालेषु अस्ति चेत् जगतः उपासना कर्तव्या, किन्तु वयं जगतः उपासनां न कुर्मः वा जगतः उपासना न कर्तव्या, कारणं सर्वकालेषु इदं जगत् नास्ति। एतस्य जगतः प्रतीतिः भवति, किन्तु सा प्रतीतिः अपि मृषा अस्ति, मिथ्या अस्ति। अतः अत्र उक्तं तत्र भ्रमः अस्ति। अधिष्ठानं स्वयम् अध्यारोपित वस्तुरूपेण एव प्रतीतिर्जायते। एतस्य प्रतीतिः भवति, किन्तु यस्य प्रतीतिः भवति तस्य सर्वकालीना सत्ता अस्ति इति अस्माभिः न स्वीकर्तव्यं, कदापि न स्वीकर्तव्यम्। अस्माकं स्वभावः तादृशः अस्ति। यस्य प्रतीतिः भवति सा प्रतीतिः चिरन्तना अस्ति, सत्यं, दीर्घकालीना अस्ति, सत्यं, किन्तु शाश्वतरूपेण नास्ति। गतजन्मनि अस्माभिः काचित् प्रतीतिः कृता स्यात्, किन्तु सा प्रतीतिः इदानीं वर्तते। बाल्यावस्थायाम् अस्माभिः काचित् प्रतीतिः कृता स्यात्, किन्तु तस्याः प्रतीतेः अनुभूतिः अनुभवः इदानीं वर्तमानकाले अस्ति किं? नास्ति। तर्हि प्रतीतिः भ्रान्तिरूपेण वर्तते, भ्रमेण अस्ति। आभाति, आभाति नाम तस्य केवलः एकः आभासः भवति, किन्तु नास्ति, भ्रमः अस्ति, मोहः अस्ति इति कृत्वा प्रतीतिः भवति। पुनरेकवारं तत्र जले स्थलं, स्थले जलम्। श्रीमद्भागवत महापुराणे तृतीयस्कन्धे मैत्रेय विदुरयोः संवादे आगच्छति अयं प्रसङ्गः। मनुष्यः यथा यथा सुखं प्राप्तुं यतते तथा तथा सः दुःखं प्राप्नोति। तर्हि अत्र भ्रमः, भ्रान्तिः। जगति सुखम् अस्ति इति विचिन्त्य यदि कश्चित् गच्छति, चलति, कार्यं करोति चेत् मृषा अस्ति, मिथ्या अस्ति, भ्रान्तिः अस्ति, गुणादिवत् केवलम् आरोपः अस्ति, भ्रमः अस्ति। किन्तु जगति सुखं नास्ति। एतत् जगत् येन निर्मितम् अस्ति तस्य ज्ञानेन सुखम् अस्ति। एकेन विज्ञातेन सर्वं विज्ञातं भवति। अस्माभिः सर्वेषामपि पदार्थानां ज्ञानाय यत्नः न कर्तव्यः। सर्वेषामपि पदार्थानां वस्तूनां बोधाय अस्माभिः प्रयत्नः न कर्तव्यः। किन्तु एते सर्वेपि पदार्थाः, एतानि सर्वाण्यपि वस्तूनि, एते सर्वेपि जीवाः यस्मात् कारणात् सन्ति तत् कारणम् अस्माभिः ज्ञेयं भवति। तत् तत्त्वं नाम ब्रह्मतत्त्वम्। एकेन विज्ञातेन सर्वं विज्ञातं भवति। यदि एकम् ईश्वरं वयं ज्ञास्यामः चेत् सर्वमपि ज्ञास्यामः, किन्तु एतस्य एकस्य ज्ञानं नास्ति चेत् तस्य वस्तुनः ज्ञानं न भविष्यति। अस्माकं सर्वेषामपि एकः समानः अनुभवः वर्तते। एतस्मिन् जगति येषां पदार्थानां ज्ञानम् अस्ति, येषां वस्तूनां ज्ञानम् अस्ति, येषां जीवानां ज्ञानम् अस्ति, ततोप्यधिकाः पदार्थाः, ततोप्यधिकाः जीवाः, ततोप्यधिकानि वस्तूनि सन्ति येषां
ज्ञानं नास्ति। वयं किं किं जानीमः इत्यस्य एका सूची भवति चेत् सा सूची न्यूना भवति, किन्तु किं किं वयं न जानीमः इत्यस्य एका सूची भवति चेत् सा सूची बहु दीर्घा भवति, आवलिः। अस्माभिः अद्य निर्णयः कर्तव्यः एतस्मिन् विषये। सामान्यः अयं सिद्धान्तः इदानीमेव निर्णयं कर्तुं शक्यते, किन्तु कदाचित् अस्माकं मनसि तादृशः भ्रमः अस्ति, अहं शास्त्राणि शृणोमि, शास्त्राणि पठामि, बहु ज्ञानमस्ति, अहं जगतः सम्पूर्णं परिचयम् आदधामि। एतादृशः कदाचित् अस्माकं भ्रमः अस्ति। किन्तु किं किं जानीमः इत्यस्य एका आवलिः, किं किं न जानीमः इत्यस्य एका आवलिः, किन्तु न जानीमः इत्यस्य आवलिः दीर्घा अस्ति। अस्माकं परिचितं क्षेत्रं यदस्ति तस्य परिचितस्य क्षेत्रस्यापि परिमितं ज्ञानम् अस्ति, तस्य क्षेत्रस्यापि पूर्णं ज्ञानं नास्ति। यथा अहं संस्कृतक्षेत्रे अस्मि तर्हि संस्कृतक्षेत्रे कियन्तः ग्रन्थाः सन्ति, तेषु ग्रन्थेषु कति ग्रन्थानां ज्ञानम् अस्ति चेत् सा ग्रन्थावली न्यूना अस्ति, किन्तु येषां ग्रन्थानां परिचयः नास्ति, बोधः नास्ति, सा ग्रन्थावली बहु दीर्घा अस्ति। अतः अस्माकं परिचितं क्षेत्रमपि पूर्णरूपेण परिचितं नास्ति। तथापि अस्माभिः किं विचार्यते, जगति एतदेव विचार्यते यत् जगतः परिचयः अस्ति, जगतः प्रतीतिः अस्ति, जगद्विषये अहं जानामि, किमपि न जानीमः, जानामि इति न जानीमः, अस्माकं सर्वेषामपि पक्षात् वदामि, सर्वेषां। कारणं जीवात्मनः काचिदेका मर्यादा वर्तते। अस्माभिः विचार्यते अहम् अधिकं जानामि, अतः ज्ञानस्य यद् क्षेत्रमस्ति ततोप्यधिकम् उन्नतम्, उत्कृष्टं, विस्तृतं, विशालं क्षेत्रं वर्तते अज्ञानस्य। ज्ञानस्य क्षेत्रं यदस्ति अस्माकं ज्ञानस्य क्षेत्रं तत् परिसीमितमस्ति, निर्धारितमस्ति, निश्चितमस्ति, किन्तु अज्ञानस्य क्षेत्रं बहु विस्तृतमस्ति। यदि कश्चित् पृच्छति, प्रेम्णा उपविश्य कश्चित् पृच्छति, भवान् वदतु कस्य कस्य विषये ज्ञानमस्ति, गणयन्तु। एतस्य ज्ञानमस्ति, एतस्य ज्ञानमस्ति, विविधानां वस्तूनां, पदार्थानां, शब्दानां, ग्रन्थानां, योनिनाम् अस्माभिः उल्लेखपूर्वकं ज्ञानमस्ति ज्ञानमस्ति इति उच्यते। पश्चात् स एव पृच्छति, इदानीं कस्य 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 विषये वा कस्मिन् कस्मिन् विषये भवतः ज्ञानं नास्ति तदेकवारं सूचयतु। तर्हि तत्र तु अनन्तराशिः अस्ति, सीमा एव नास्ति तस्य। अतः अस्माभिः निर्णयः कर्तव्यः भवति यत् इदं जगत् यत् प्रतीयते तद् मृषा अस्ति, गुणादिवत् मृषा अस्ति, निरर्थकम् अस्ति। तत्र यात्राकरणेन अधिकः लाभः नास्ति। कदाचित् इतः अस्माकं गमनं भवति, तर्हि उपरि गत्वा यावत् शास्त्राणाम् अभ्यासः अस्ति तावदहं कथयामि। उपरि गत्वा महापुरुषैः, ऋषिभिः, मुनिभिः ग्रन्थानां यद्वर्णनं विहितमस्ति तद्वर्णनं पठित्वा इदम् अहं कथयामि, यदिदानीं वदामि। मरणं भवति, अस्माकं गमनं भवति कर्मानुगुणं चेत् उपरि गत्वा ईश्वरः कदापि न प्रक्ष्यति यत् जगत् विषये त्वया किमपि ज्ञातं वा न ज्ञातं, तत् जगत् मम सर्जनमासीत्, अतः मम सर्जनं त्वया अनुभूतं, अवलोकितं, ज्ञातं, पूर्णतया तस्य बोधः त्वया सम्प्राप्तः इति प्रश्नः तत्र भगवान् न प्रक्ष्यति। किन्तु इदं जगत् येन निर्मितमासीत्, तस्य विषये त्वया ज्ञेयमासीत्, तत्त्वया ज्ञातं वा न ज्ञातं तत् कथयतु। अतः निष्कर्षः, परिपाकः अस्माभिः तत्र देयः भविष्यति, किन्तु अयं भविष्यति एकेन विज्ञातेन सर्वं विज्ञातं भवति। तर्हि येन एकेन सर्वं विज्ञातं भवति तद् एकं त्वया ज्ञातं वा न ज्ञातं। परमात्मना यद् सृष्टं 84,00,000 योनयः सन्ति, किन्तु तासां सर्वासां योनीनां त्वया ज्ञानं प्राप्तं वा न प्राप्तम् इति भगवान् न प्रक्ष्यति। किन्तु एतत् सर्वं येन निर्मितमस्ति तस्य विषये त्वया किं ज्ञातं तत् प्रक्ष्यते। एतादृशः अत्र एकः सिद्धान्तः अस्माभिः शास्त्रेषु पठितः वर्तते। कालः जातः इति कृत्वा अयं जनः अत्रैव विरमति। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।